मन्दाक्षरागतरलीकृतिपारतन्त्र्यात् कामाक्षि मन्थरतरान्त्वदपाङ्गडोलाम् आरुह्य मन्दमतिकौतुकशालिचक्षुः आनन्दमेति मुहुरर्धशशाङ्कमौलेः। मन्दाक्षरागतरलीकृतिपारतन्त्र्यात् is a compound word. कामाक्षि मंथरतराम, मंथरा थास महाप्रणः. त्वदपाङ्गडोलाम is a compound word. मंथरतरान् त्वदपाङ्गडोलाम because of sandhi anuswara changes to nu there. मन्दाक्षरागतरलीकृतिपारतन्त्र्यात् कामाक्षि मंथरतरान् त्वदपाङ्गडोलाम् आरुह्य मन्दम् अतिकौतुकशाली is a compound word. मन्दमतिकौतुकशाली चक्षुः आनन्दम् एति आनन्दमेति मुहुः विसर्ग changes to रेफा अर्धशशाङ्कमौलेः is a compound word. मुहुरर्धशशाङ्कमौलेः because of sandhi. आरुह्य मन्दमतिकौतुकशालिचक्षुः आनन्दमेति मुहुरर्धशशाङ्कमौलेः। मन्दाक्षरागतरलीकृतिपारतन्त्र्यात् कामाक्षि मन्थरतरान् त्वदपाङ्गडोलाम् आरुह्य मन्दमतिकौतुकशालिचक्षुः आनन्दमेति मुहुरर्धशशाङ्कमौलेः। त्रय्यम्बकं त्रिपुरसुन्दरि हर्म्यभूमिः अङ्गं विहारसरसी करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयं कामाक्षि विश्वमपि वीक्षणभूभृतस्ते। त्रय्यम्बकम is a compound word. Tripurasundari is a compound word. त्रय्यम्बकं त्रिपुरसुन्दरि because of sandhi anuswara changes to another. Harmyabhumihi is a compound word. Bhamaha pranaha. Angam viharasarasi is a compound word. Angam viharasarasi because of sandhi anuswara changes to the nasal of va. Karuna pravaha is a compound word. त्रय्यम्बकं त्रिपुरसुन्दरि हर्म्यभूमिः अङ्गं विहारसरसी करुणाप्रवाहः। दासाः विसर्ग changes to sh there. च दासाश्च वासवमुखाः is a compound word. खामः प्रणः विसर्ग changes to उपध्मानीय परिपालनीयं वासवमुखाः परिपालनीयं because of sandhi. कामाक्षि विश्वम अपि विश्वमपि वीक्षणभूभृतः is a compound word. Both bhasamah pranah visarga changes to su there. Te वीक्षणभूभृतस्ते because of sandhi. दासाश्च वासवमुखाः परिपालनीयं कामाक्षि विश्वमपि वीक्षणभूभृतस्ते। त्रय्यम्बकं त्रिपुरसुन्दरि हर्म्यभूमिः अङ्गं विहारसरसी करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयं कामाक्षि विश्वमपि वीक्षणभूभृतस्ते।